षष्ठी कक्षायाः रुचिरा पाठ्यपुस्तकस्य अध्ययने सर्वेषां स्वागतम्। अद्य वयं प्रथमं पाठं पठामः। पाठस्य नाम अस्ति अकारान्तपुल्लिङ्गः। संस्कृते त्रिविधाः शब्दाः सन्ति, यथा पुल्लिङ्गशब्दाः, स्त्रीलिङ्गशब्दाः, नपुंसकलिङ्गशब्दाः च। पुल्लिङ्गशब्दः एकवचनम्। अत्र पुल्लिङ्गशब्दाः लिखिताः सन्ति। पश्यामः। शौचिकः, शुनकः, स्यूतः, कृषकः, गजः, चन्द्रः। शब्दानां वर्णविच्छेदं पश्यामः। शौचिकः शब्दस्य मूलशब्दः अस्ति शौचिक। अस्य वर्णविच्छेदम् एवं भवति। स युक्त औ सौ, च युक्त इ चि, क युक्त अ क, शौचिक। काकः मूलशब्दः अस्ति काक। अस्य वर्णविच्छेदं भवति क युक्त आ का, क युक्त अ क, काक। गजः अस्य शब्दस्य मूलशब्दः अस्ति गज। ग युक्त अ ग, ज युक्त अ ज। शब्दानाम् अन्ते अकारः अस्ति, अतः एते सर्वे अकारान्त पुल्लिङ्गशब्दाः सन्ति। क्रियापदम् एकवचनं गायति, धावति, क्रीडति। अकारान्त पुल्लिङ्गशब्दस्य एकवचनस्य अन्ते अह इति ध्वनिः श्रूयते, यथा बालकः, आसन्दः, चषकः। अन्ते अह इति ध्वनिः श्रूयते। क्रियापदस्य एकवचनस्य अन्ते ति इति ध्वनिः श्रूयते, यथा करोति, बुक्कति, धावति। ति इति ध्वनिः श्रूयते। एषः, सः, कः इति सर्वनामशब्दानां प्रयोगं पश्यामः। एषः, सः, कः इति शब्दाः सर्वनामशब्दाः सन्ति। सर्वे एकवचने प्रयुक्ताः भवन्ति। एषः शब्दः समीपवस्तुसूचनार्थं प्रयोगः भवति। सः शब्दः दूरस्थवस्तुसूचनार्थं प्रयोगः भवति। कः शब्दः प्रश्नकरणार्थं प्रयोगः भवति। अधुना वाक्यं पश्यामः। एषः कः, एषः शौचिकः। एषः कः, एषः शौचिकः। सः कः, सः शुनकः। सः कः, सः शुनकः। एषः कः अस्ति, एषः स्यूतः अस्ति। एषः कः अस्ति, एषः स्यूतः अस्ति। सः कः अस्ति, सः कृषकः अस्ति। अधुना अकारान्त पुल्लिङ्गशब्दस्य द्विवचनरूपं पश्यामः। शुनकौ, स्यूतौ, कृषकौ, शौचिकौ। क्रियापदं क्रियापदस्य द्विवचनरूपं पश्यामः। गायतः, धावतः, क्रीडतः। अकारान्त पुल्लिङ्गशब्दस्य द्विवचनस्य अन्ते औ इति ध्वनिः श्रूयते, यथा बालकौ, गायकौ, अश्वौ। सर्वेषां शब्दानाम् अन्ते औ इति भवति। क्रियापदस्य द्विवचनस्य अन्ते तः इति ध्वनिः श्रूयते, यथा पठतः, गायतः, धावतः। अन्ते
तः इति ध्वनिः श्रूयते। एतौ तौ कौ इति द्विवचन सर्वनाम शब्दानां प्रयोगं पश्यामः। एतौ तौ कौ इति सर्वनाम शब्दाः सन्ति। सर्वे द्विवचने प्रयुक्ताः भवन्ति। एषः इति शब्दस्य द्विवचनरूपमस्ति एतौ। सः इति शब्दस्य द्विवचनरूपमस्ति तौ। कः इति शब्दस्य द्विवचनरूपमस्ति कौ। अधुना वाक्यं पश्यामः। एतौ कौ एतौ शुनकौ स्तः। एतौ कौ एतौ शुनकौ स्तः। तौ कौ तौ गजौ स्तः। एतौ कौ एतौ दीपौ। एतौ कौ एतौ दीपौ। तौ कौ तौ शौचिकौ। एषः इति शब्दस्य द्विवचनरूपमस्ति एतौ। दूरस्थवस्तुसूचनार्थम् एतौ शब्दस्य प्रयोगः भवति। सः इति शब्दस्य द्विवचनरूपमस्ति तौ। दूरस्थवस्तुसूचनार्थं तौ इति शब्दस्य प्रयोगः भवति। कौ इति शब्दः कः इति शब्दस्य द्विवचनरूपम् अस्ति। प्रश्नकरणार्थं कौ इति शब्दस्य प्रयोगः भवति। अकारान्तपुल्लिङ्गशब्दाः बहुवचनं। शौचिकाः, शुनकाः, स्यूताः, कृषकाः। क्रियापदं बहुवचनं। क्रियापदस्य बहुवचनरूपं पश्यामः। गायन्ति, धावन्ति, क्रीडन्ति। अकारान्त बहुवचनपदस्य अन्ते आह इति ध्वनिः श्रूयते। यथा बालकाः, सिंहाः, गजाः। अन्ते आह इति ध्वनिः श्रूयते। क्रियापदस्य बहुवचनस्य अन्ते अन्ति इति पदस्य प्रयोगः भवति। सन्ति, गर्जन्ति, चलन्ति। अन्ते अन्ति इति ध्वनिः श्रूयते। एते, ते, के इति शब्दानां प्रयोगं पश्यामः। एते, ते, के इति शब्दाः सर्वनामशब्दाः सन्ति। सर्वे शब्दाः बहुवचने प्रयुक्ताः भवन्ति। एषः इति शब्दस्य बहुवचनरूपमस्ति एते। सः इति शब्दस्य बहुवचनरूपमस्ति ते। कः इति शब्दस्य बहुवचनरूपमस्ति के। एते इति शब्दः समीपस्थवस्तुसूचनार्थं बहुवचने प्रयुक्तः भवति। ते इति शब्दः दूरस्थवस्तुसूचनार्थं बहुवचने प्रयुक्तः भवति। के इति शब्दः प्रश्नकरणार्थं बहुवचने व्यवहारः भवति। अधुना वाक्यं पश्यामः। एते के एते आसन्दाः। एते के एते आसन्दाः। ते के ते चषकाः। एते के एते दीपाः सन्ति। एते के एते दीपाः सन्ति। ते के ते कृषकाः सन्ति। ते के ते कृषकाः सन्ति।